Namaste, friends. Durga means fort. Mother Durga is like a fort that surrounds our consciousness and protects us from various fears and diseases. And Durga Saptashloki is a prayer, a powerful prayer consisting of seven verses. It is from Markandeya Purana. Markandeya is a sage who was destined to die as a child but escaped death with the blessings of Shiva.

स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि कात्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते शरणागतदीनार्तपरित्राणपरायणे हरे देवी नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तु ते रोगान् अशेषान् तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति सर्वा बाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम् ओ तत्सत् सर्वं श्रीकृष्णार्पणमस्तु ಲೋಕ ಸಮಸ್ತ ಸುಖಿೋ ಜನಾಖಿೋ ಬಾವತ್ ಭೂಮಂಡಲೇ ಸನಾತನಧರ್ಮೋ ವರ್ಧತ ವಿಶೇಷ ವಿಶೇಷತಃ ಭರ್ತಂಡೆ ಅಮರಿಕಾವರ್ಷಿಬೆಟ್ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ